किंचन विद्यते विमृशतां यस्मात् परस्मात् विभुः तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये दक्षिणामूर्तये तुभ्यं वटमूलनिवासिनि ध्यानेकनिरताङ्गाय नमः। रुद्राय शम्भवे। अत्र यस्तने बौद्धमत निरासे क्षणिक विज्ञानवादिनां मतं स्थिरत्वं क्षणिकत्वं च प्रमाणां चिन्तया स्थितम् अप्यसंवादरूपं च विरुद्धं तत्कथं भवेत्। यावन्न सर्वभावानाम् एकत्वेन व्यवस्थितिः परेण क्षणभङ्गस्य परामर्शः क्षणद्वयोर्सन्धायकः स्मृतिप्रत्ययः अनिवार्यम् इति कथयति। तच्च चित्यैक्ये सति एव एतत् शिवात्मकं ततो अप्येतत् शिवात्मत्वं भावानाम् उपपद्यते तथार्थावगतिर्वाक्यात् पदत्वा उपपद्यते। क्षणिकत्वेन शब्दानाम् अनभिव्यक्तितोऽपि वा स्फोटाव्यङ्ग्यपक्षे तु तत्रापि क्रमता कथम्। इदानीं स्फोटवादमतम् उत्थाय तस्य तत्र काचन अनुपत्तिः प्रदर्श्यते। स्फोटाभिव्यङ्ग्यपक्षे तु तत्रापि क्रमता तृतीयक्षणविध्वंसिनः तृतीयक्षणविध्वंसिनः यस्ताः सन्तो अर्थं बोधयन्ति तथा अननुभवात् समस्तापि न तेषाम् आशुविनाशित्वेन सामस्त्यासंभवात् तथा च वर्णैरर्थप्रत्यय एव न भवितव्यः किन्तु व्यवहारे अर्थप्रत्ययो जायते। कथम जी व्यवहारे न हि अयम अर्थप्रत्ययो अहेतुको भवितुमर्हति वर्णसमूहात् पदार्थप्रतीतौ कश्चित् बुद्धेरङ्गीकरणीय एव स तु वैयाकरणानां मते स्फोट इति कथ्यते। स चायं स्फोटो निरवयवो नित्य एकः क्रमरहितश्चेति वैयाकरणानाम् एतावता स्फोटवादः स्फोट इति पदं परिभाषितम्। तत्रैव सति जनानां मनसि यं भ्रान्तिर्भवति यद् वर्णाः अर्थप्रत्ययं जनयन्ति। अत्र केचन वर्णस्फोटवादिनः एभ्यः पूर्वोत्तरापि आसन्। उपवर्षाचार्यः वर्णस्फोटवादी वर्णस्फोटः वर्णा एव तु शब्दाः इति उपवर्षाचार्यमतमस्ति। किन्तु एष हि स्फोटो वर्णैरभिव्यक्तो अर्थबोधं कारयति। तत्रैव सति जनानाम् भ्रान्तिर्भवति यद् वर्णाः अर्थप्रत्ययं जनयन्ति। एतमेव मतं खण्डयितुम् उपक्रमते। तथैति वर्णसमूहात् पदात् पदसमूहात् वाक्यात् वा अर्थप्रतीतिर्न सिद्ध्यति। असिद्धौ हेतुः महा क्षणिकत्वम्। क्षणिकत्वं बौद्धानां मतं वर्तते। बौद्धमते वैयाकरणमतं कथं खण्ड्यते इत्यस्य विवेचनं भवति। नहीं क्षणिकत्वं च सर्वत्रापि शब्दानां क्षणिकत्वं तु धिषणावस्थायत्वं स्वीकृतं खलु। तृतीयक्षणे नाशः वर्तते एव शब्दानां। तो ये पिपीलिकासारण्येन यत्स्माकं स्फोटवादः यः विखण्ड्यते तत्रापि शब्दस्तु नष्ट एव उत्पन्नः स च नष्टः शब्दः। शब्द इति चेत् नातः प्रभवात् उत्पन्न शब्दः वर्णः अग्रिमवर्णे स्वसंस्कारमाधाय नश्यति। तृतीयक्षणध्वंसिनः एवम् अतः एवं रीत्या सर्वेषां नहीं असौ कथयति यत् अर्थप्रतीतिर्न सिद्ध्यति। वर्णसमूहात् पदात् पदसमूहात् वाक्यात् वा अर्थप्रतीतिर्न सिद्ध्यति। सिद्धौ हेतुं आह क्षणिकत्वेनेति। अत्र एकः शब्द इति चेत् नातः प्रभवात् प्रत्यक्षानुमानाभ्याम् अस्य सूत्रव्याख्याने सूत्रभाष्ये एकः पिपीलिकासरणिन्यायः वर्तते। पिपीलिकासरणिः अन्तिमः वर्णः प्रथमवर्णम् आहत्य सर्वेषाम् अर्थस्य अवबोधकः भवति। आहत्य अवबोधः भवति। शब्दानां वर्णानां क्षणिकत्वात्
न तु यद्यपि वर्णाः क्षणिकाः तथापि ते अभिव्यक्तिं सम्पाद्य विनश्यन्ति इति चेत् न। क्षण क्षण क्षणवत् इति शब्दानाम् अभिव्यक्ति शब्दविषयेपि अस्य मतं ये बौद्धमते वैयाकतं यद्वा अस्य मते स्पष्टं नास्ति तत्र खण्ड्यते इति। अच्छा, व्यस्तैः समस्तैरपि वा तैरथावगजनना सम्भवात् इति पूर्वमेव व्याख्यातं। तदभिप्रीत्याह अनभिव्यक्तोऽपि चेत् ननु मा भूत् वर्णैः समस्तैर्व्यस्तैर्वा अर्थप्रतीतिः स्फुटत्वात् स्फुटतत्वादेव अभिव्यक्ता भवेयुरिति चेत् स्फुटतत्वात् स्फुटः जी भवद्भिः सत्यं भवद्भिः स्फोटतत्त्वं निष्क्रमकं निरवयवं नित्यमेव च स्वीक्रियते वाक्यार्थबोधे क्रमोऽनुभूयते। यदि स्फोट एव अर्थबोधे हेतुः तर्हि क्रमरहितात् स्फोटात् क्रमिकार्थप्रतीतिः जायते इति कथमेतत्? जी जी सम्यक्। अन्यञ्च अर्थप्रतीतिस्तुभागशो भवति, अर्थात एक पदार्थ बोधे जाते अपर पदार्थ बोध उपपन्नो भवति, स्फोटस्तु भागरहितः इति कथं कार्य कारणयोः संगतिः स्यात्। अपरं च स्फोटः शब्दस्यात्मा नश्वरस्य शब्दतत्त्वस्य नित्यः स्फोटम् आत्मा इत्यादि अपि असंगतमेव। किंच तथा भद्रहेरिणा उक्तम् अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरम् इति। तस्मात् अनादिनिधनाद् अक्षरादिकात् कारणात् आभास रूप वस्तूनां विवर्त स्वरूप पदार्थानां ग्रहः ज्ञानं नो भवेत् न स्यात्। तथा तस्मादेवं विधेयर्थे युक्तता स्यादिह ऐक्यता तथा आत्मेच्छावशात् नाक्ष ग्रामे चेष्टोपपद्यते इष्टोपपत्तिः। तस्माद् उपर्युक्त विचारे एवं विधेयर्थे पदात् वाक्यात् अर्थावबोधने अपि यः भवन्मते ऐक्यतः एक परम शिवात्मक सत्ता स्वीकारादेव युक्तता संगतिः स्यात्। ऐक्यता तर्हि एव भविष्यति यदि पदात् वाक्यावबोधने सति एव भवन्मते ऐक्यं सिद्ध्येत। शाब्दबोधे परमशिवस्य हेतुताया अनिवार्यतां प्रदर्श्य इदानीं शब्दोच्चारणे इन्द्रिय प्रत्यक्षे वा तो स्पष्टमेव अधिकं स्पष्टं वर्तते। मूर्तचोदक वैकल्य मनश्चेत् प्रेर्यता अस्य नो एकत्वे पुनरीदृक्स्यात् सर्वत्रैव युक्तता। शाब्दबोधे परमशिवस्य हेतुताया अनिवार्यतां प्रदर्श्य इदानीं शब्दोच्चारणे इन्द्रिय प्रत्यक्षे वापि तां पुष्णाति तथात्मेच्छा इति। तथा परमशिवतत्त्वस्य अनंगीकरणात् आत्मेच्छावशादिति तथा चोक्तं पाणिनिशिक्षायाम्। आत्मा बुद्ध्या समेत्यर्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सप्रेरयति मारुतम्। जी सप्रेरयति मारुतम्। आत्मा अक्षग्रामे ये अस्य पाणिनीयदृशा वर्णोच्चारणं कथं भवति? सप्रेरयति मारुतम्। आत्मा च भवन्मते मूर्तः तस्मात् मूर्तस्य आत्मना प्रेरकत्वं न संभव भवीति। अतः मूर्तश्चोदक वैकल्यात् मनश्चेत् प्रेर्यतास्य नो एकत्वे पुनरीदृक्स्यात् सर्वत्रैव हि युक्तता। आत्मा भवन्मते मूर्तः तस्मात् आत्मना प्रेरकत्वं। हाँ जी, मूर्तस्य प्रेरकत्वं कुतो न स्यात्? मूर्तचोदक वैकल्यात् मनश्चेत् प्रेर्यता अस्य नो मन अस्य प्रेर्यता नास्ति। प्रेरकत्वं भवति प्रेर्यता बुद्धेः आत्मा बुद्ध्या समेत्यर्थान् मनो बुद्धेः विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतम्।
तो मूर्त मूर्त आत्मा मूर्त पदार्थे आत्मनः प्रेर्यत्वम् अत्र निर्यते, प्रेरकत्वं नहीं, प्रेरकत्वं तो अस्ति एव। आत्मा बुद्ध्या समेत्यर्थान् मनोयुङ्क्ते विवक्षया इति शिक्षा रीत्या आत्मनः प्रेरकत्वं तु वर्तते, प्रेर्यता नास्ति, प्रेर्यत्वं नास्ति। न प्रेरकत्वाभावे अस्य मनसः प्रेर्यता प्रेरणा प्रेरणानुयोगित्वं न स्यात्। यदि आत्मा मनो न प्रेरयेत तर्हि मनः कथम इन्द्रियाणां प्रेरकत्वं स्यात् इति तात्पर्यम्। मनसा अपि उपनिषदा अपि कथयन्ति मनसा प्रेरकत्वम् आसीत्। तस्मादितात्म अस्मन्मते तु परमशिवस्य मूर्ता मूर्त सर्ववैशिष्ट्य विशिष्टत्वात् न कापि विसंगति। सिद्धांति मते परमशिवस्य मूर्त अमूर्त सर्ववैशिष्ट्य विशिष्टत्वात्। पुरा एकवारं मूर्तं पदम् इति वाच्यवाचक इति अस्मिन् अर्थे प्रयुक्तम् अस्ति। इहापि तथैव भवितव्यम्। कथं मूर्तं नाम अमूर्तं पदं वाच्यम्, अमूर्तं वाच्यं, मूर्तं वाचकम्, अमूर्तं वाचकं, मूर्तं वाच्यम्। मनसो अभिन्नकालत्वात् स्मृतिज्ञानम् अथोच्यते। प्रारब्धश्च समाप्तश्च वर्तमान कथा वर्तमान क्रमात् मनु वर्तमान अत्र काचित् अशुद्धि वर्तते। भवतां पाठे किमस्ति? अत्र मनसो भिन्नकालत्वात्, मनसो अभिन्नकालत्वात् अत्र एक मूर्तचोदक कैवल्यात् तदेव खलु अत्र उच्यते वा? नहीं शताधिकचतुर्थः अत्र मनसो भिन्नकालत्वात्, मनसो भिन्नकालत्वात् मात्रमेव एतत् यतः पूर्वापरात्मना आत्मता क्रियायाः कारकाणां हि क्रमो अस्त्येव स्वकर्मणि। मनसो भिन्नकालत्वात् अस्य पूर्वतरम् अस्य पूर्ववर्तिनं मनसो भिन्नकालत्वात् स्मृतिज्ञानम् अथोच्यते। एवं प्रारब्धश्च समाप्तश्च वर्तमानः क्रियामनु। अच्छा, ग्रन्थे काचित् त्रुटिः वर्तते। वर्तमाने क्रियामनु एतत् सर्वं मनसि निधायाः प्रारब्धश्चेति। स्मृतिज्ञानं भवति वर्तमानस्य कस्यचिद्वापि कस्याश्चिदपि क्रियायाः प्रारम्भादारभ्य समाप्तिः यावत् लक्ष्यते। स्मृतिश्च वर्तमानकालिकस्य ज्ञानस्य च भवति न भवति इति एतत् सर्वं मनसि निधाय आह प्रारब्धश्चेति। प्रारब्धश्च समाप्तश्च वर्तमानः क्रियामनु। प्रक्रिया मात्रमेव इतत् यतः परात्मता क्रियायाः कारणानां हि क्रमो अस्त्येव स्वकर्मणि। यथा पूर्वपरौ शब्दौ कालैक्यं तत्र युज्यते मनसा नियते तस्य किं पदार्थस्वरूपता। एतत् एतावता यत् मनसो भिन्नकालत्वात् स्मृतिज्ञानम् अथोच्यते तत्सर्वं प्रक्रिया मात्रमेव। एवं न च पूर्वपरत्वं भविष्यद्भूत वर्तमान कालत्वादिकस्य वा व्यवहारः संसारस्य प्रक्रिया मात्रम्। अचैत्रो निषिध्यते न च पूर्वतः संसारस्य संसरणाय केवलं भवति न तु पारमार्थिकम्। प्रक्रिया मात्रस्य अन्वयः कथं भविष्यति? प्रक्रिया मात्रमेव एतत् यतः पूर्वपरात्मना क्रियायाः कारकाणां च क्रमो अस्त्येव स्वकर्मणि। यतो हि स्वकर्मणि क्रियायाः कारकाणां च क्रमः विद्यते, क्रमः उपलभ्यते, तर्हि पूर्वा अपरात्मता ये प्रक्रिया मात्रमेव एतत्। वस्तुतः
जी। अच्छा अत्र निषिध्यते न च पूर्वपरत्वादीनां भविष्यद्भूतवर्तमानत्वादिकस्य वा व्यवहारः संसारस्य प्रक्रियामात्रम्। संसारस्य संसरणाय केवलं भवति न तु पारमार्थिकम्। प्रक्रियामात्रम् एव एतत् नाम पारमार्थिकं तन्न। जी। हम्म। यत्र पूर्वापरौ शब्दौ कालैक्यं तत्र युज्यते यत्र मनसा युज्यते। नीयते तस्य किं पदार्थस्वरूपता। किं पदार्थस्वरूपता तस्य मनसा नीयते। हम्म। हाँ, पदार्थ स्वरूपता किं मनसा नीयते। नीयते यत्र पूर्वापरौ शब्दौ कालैक्यं तत्र हम्म। युज्यते। शब्दे पौर्वापर्यं भवति तत्र एक कालस्य ऐक्यं भवति। शब्दद्वयोः उच्चारणे कश्चित् व्यवधानं बहुव्यवधानं न अपेक्षते। कथं मनसा नीयते तस्य सन्निधि। किं पदार्थस्वरूपता। कालेन ऐक्यं भवति। अन्य व्याख्यां विना च किं पूर्वपरौ शब्दौ विद्यमानोः स्तः तत्रापि कालस्त्वेक एव भवति। तस्मात् वर्तमानकालिका स्मृतेर् अतीत अनुभवस्य च उभयोर्मध्ये कालिक विसङ्गतेरभावात् स्मृतिज्ञानम् उपपद्यते। उभयोर्मध्ये कालिक विसङ्गतेरभावात्। ये कालिक विसंगति है क्यों। यत्र पूर्वापरौ शब्दो कालैक्यं तत्र युज्यते। मनसा ये क्रमः नीयते। क्रियाया क्रमो अस्ति एव स्वकर्मणि इति क्रमः अत्र परिभाष्यते। मनसा नीयते तस्य किं पदार्थस्वरूपता अर्थात तस्य पदार्थस्वरूपता मनसा न नीयते इत्येव अर्थः भविष्यति। जी। तत्राह ननु कालनाम नामूर्तरूपम्। इतः परं भवतां ग्रन्थे किं मूलमात्रं वर्तते काचित् टिप्पणी जी, अपि वर्तते। मूलमात्रं वर्तते। अच्छा अत एव क्लेशः। मम पार्श्वे एकेषां केचित् डॉक्टर राधाश्याम चतुर्वेद महाभागाः सन्ति। तेषां टिप्पणी अपि वर्तते। जी। महानुभावाः लिखन्ति ननु कालं नामूर्तरूपं यद्द्रव्योपाधिमादाय कालस्य व्यवहारः क्रियते तस्यैव द्रव्यस्य रूपं कालस्यापि रूपं तस्मात् न कालो मूर्तः किन्तु तस्य द्रव्यस्य गुणो रूपम् इति चेत् तथा जलवती मेघस्य गुणो जलं गुणिनो मेघात् पृथक्कृत्य तृषार्थं चातकं प्रति नीयते तथा कालोऽपि स्वाधारोपाधेः पृथक्कृत्य कथं न नीयते न चैत एतद् दृश्यते लोके तस्माद् कालस्य एकं तस्य द्रव्यत्वादिकं च तावत् कालम् असम्भवति यावत् त्वं सर्वान्तर्यामिनीं महासत्तां नोररीकरिष्यति। एतावता ये सर्वसत्तां त्रिषार्थं चातकं सा शक्त्या मूर्तरूपत्वात् रूपं चेत न कथं गुणः गुणिनो नीयते अन्यत्र त्रिषार्थचातकं प्रति। जी। ये अमूर्त ये मेघः मूर्तस्थानीयं गुणिनः मेघात् पृथक्कृत्य तो चातकं प्रति यदि जी। तस्यैव जलरूपः जलरूपं कालोऽपि स्वाधारोपादे पृथक्कृतं जलं मेघस्य जलवती मेघस्य गुणो जलं गुणिनो मेघात् पृथक्कृत्य साधं चातकं प्रति नीयते। चातक विषय प्रसिद्धं तथा अन्यत्र जलत्व सामान्येऽपि सन् पिबति चातकः। टीचर भवतां पुस्तके पेज नंबर किमस्ति पृष्ठसङ्ख्या। अष्टा अष्ट अष्टाशी अष्टषष्टि 68 68 शताधिक शताधिक द्व्योनसप्तति
अस्मिन् प्रश्ने करणे ज्ञानसम्बन्धात् बाह्यार्थे किं न कल्प्यते, ये तु सरलं वर्तते। अथ ज्ञानं न मनसस्तज्ज्ञानम् उपपद्यते, करणत्वात् जडत्वात् तस्य चेत आत्मना अत्र किम्। जी करणे ज्ञानसम्बन्धात् बाह्यार्थे किं न गच्छते, किं न कल्प्यते, बुद्धेर्गुणत्वं मनसि प्राप्नुयादथ चेतसा। चेतसा मनसा यदि ज्ञानोत्पत्तिर्मनसि प्राप्नुयात् भानुमते तर्ह्येतव्यं यत् तर्हि एवं मन्तव्यं यत् जी चेतसा मनसा कारणेन आत्मनि अधिकरणे ज्ञानम् उत्पाद्यते च। तस्य ज्ञानस्य ये चेतसा इति मनसा पर्यायः लिखन्ति चित्तम् इति मन पर्यायः। एवं विधा पूर्वदृष्टप्रकारकः घटो अत्रास्ति इत्यात्मा प्रतिबोध्यते मनसा। ततः ततः एवं विधा आत्मा प्रतिबोध्यते मनसा तस्मात् कारणात् तदेवं पूर्वदृष्टस्य वर्णना सदृशं भवेत्। तस्मात् कारणात् एवं पूर्वकथनानुसारेण इदं प्रतिबोधनं पूर्वदृष्टस्य घटस्य वर्णनायाः सदृशं भवेत्। वर्णनायाः सादृश्यं नाम तद्घटस्तद्घटः जी तद्घटस्तद्घटः इति प्रमा भवति। कथं तद्घटस्तद्घटः इति प्रतिभिज्ञास्वरूपेण वर्णनेन च चैतन्यं तदेवं पूर्वदृष्टस्य वर्णना सदृशं भवेत्। वर्णनायां सादृश्यम् एव भवति। एवं विधो घटो अत्रास्त इति आत्मा प्रतिबोध्यते। एवं विधो स्वात्मशक्ति समावेशाद अमूर्ता वेशता कथम। स्वात्मशक्ति समावेशात नूतवर्णेन इदम् आयातं यद् मनसा आत्मा प्रतिबुध्यते तस्य इदं तात्पर्यं यद् मन एतावत् कथंचिन मात्रया चैतन्येन संयुक्तमस्ति। तच्च स्वशक्तेः समावेशात् साहाय्येन आत्मनो बोधं कारयति। जी तर्हि अमूर्ता आवेशतं मूर्तेन मनसा सह अमूर्तस्य आवेशता संयोगः कथम्। मूर्तयोरेव संयोग निष्पत्तेः। ननु तेन मनसा वा अर्धावबोधे जाते तदात्मना चेत् तेन मनसा युक्तेन आत्मना किं क्रियते न च विषयस्वरूपात्मसंयोगः इति वाच्यम्। अव्यवदेशो एकस्मिन् स्थाने काले च वर्तमानयोरेव संयोगात्। जी अत्र तु आत्मा शरीरावच्छेदेन अंतर्वर्ती विषयश्च बाह्यप्रदेशे संस्थिता इति देशयोर्भिन्नत्वम् इत्याह मनसा इति। मनसो मध्यमपरिमाणत्वात् आत्मनश्च विभक्त्वात् मनसा पदार्थेन सह आत्मा। ये मन इति यतो हि अंतःकरणचतुष्टयं न मन्यते आगमिकाः केवलम् अंतःकरणत्रितयम् एव मन्यते। मन इति त्रिसॄणां ग्रहणं भवति इति उक्ते सति मनोबुद्धि अहङ्कारयोः। मनसो मध्यमपरिमाणत्वात् आत्मनश्च विभुत्वात् मनसा पदार्थेन सह आत्मा सन्निकृष्यते इति आत्मनसो तद्देशित्वम् एकदेशित्वम् उच्यते उपपन्नं भवति। मनसा तेन वा सम्प्रतीतेऽर्थे क्रियते किं तदात्मना तत्स्वरूपात्मसंयोगः संयोगो भिन्नदेशयोः। मनसा वेदितार्थस्य तद्देशित्वम् अथ उच्यते वर्णिते योगितार्थस्य यदि वा तत्स्वरूपता। वर्णिते योगिताकस्य यदि वा तत्स्वरूपता मनसा वेदितार्थस्य तद्देशित्वं यदि उच्यते
तर्हि वर्ण तस्य योगिता पूर्वस्मिन् वर्णिते प्रत्यक्षीकृते योगिता संयुक्तता संयुक्तता कस्य वर्ण्यते आत्मना सह न कथमपि इत्यादि कस्य पदार्थस्य वर्ण्यते कस्य न कस्यापि इति भावः चैतन्येन अप्यमूर्तेता अन्यस्य कीदृशी किं स्वयं तत् प्रमेयत्वम् अस्य चेत् अतिरेकतः मनसा किमक्षेण न चेत् परम एवं तदन्धपारम्पर्यम् पारम्पर्यत्वरूपमिदं स्फुटम् यदा अनेन मधुसूदन स्वामिना लिखितं तत्रयं प्रयोगः अंतःकरणात् हृदयात् अंतःकरणात् संस्कृता वृत्तिः क्षुरादि द्वारा बहिर्निर्गम्य व्याप्यान् घटादीन् व्याप्नुवती सति घटस्य ज्ञानाकारकम् आवरणं भङ्क्त्वा तेन सौरालोकादिवत् सौरालोकादिवत् झटिति संकोच विकासः प्राप्नोति एवम् अत्र प्रयोगः वर्तते तेन अयं घटः इति प्रमा भवति तदत्र अनेन तत् अत्र न स्वीकृतम् चैतन्याप्यमूर्तेन मिश्रिता न अन्यस्य किद् ननु तस्य आत्मना अतिरेकतः भावेपि सार्वविभक्तिकं तत्प्रमेयत्वं तस्य विषयस्य प्रमेयत्वं प्रमाविषयत्वं चेत् यदि मन्यते भवता तर्हि मनसा इन्द्रियाणां च किं सार्थक्यम् अपि च एकोऽपि विषयः स्वयं प्रमेयः सञ्जातश्चेत् अन्येषामपि विषयाणां स्वप्रमेयत्वम् आपतिष्यति इति अन्धपरम्परा पारम्पर्यत्वं स्फुटमेव अन्यमपि च दोषं प्रकटयति किमित्यादिना मनसा किमक्षेण तेन चेत् तत्परम्परा किं स्वयं तत्प्रमेयत्वम् अस्य चेत् अतिरेकतः ईदृश प्रयोगः सोमानन्देन सिद्ध सोमानन्दपादेन नाधिगतम् ज्ञाते तु किम आत्मप्रेरणेनात्र ज्ञाते भावहि ज्ञाते तु ज्ञानरूपत्वात् प्रणं केन हेतुना यदि आत्मनः प्रेरकत्वं मन्यते तो प्रेरणेनात्र ज्ञाते अज्ञाते अथवा बहिः ज्ञाते तु ज्ञानरूपत्वात् प्रेरणे हेतुना प्रेरणम् नित्यविपराञ्चिखानि तृणत् स्वयंभू इत्यत्र अनेन अत्र न स्वीकृतं नाधिगतं पुरा अज्ञाते मुत्रया हीति प्रेर्यते केन मानसं प्रेर्यते प्रेरण तत्कर्तृद्वयैक्यात् उपपद्यते। अब ये अज्ञाते भी ज्ञाते अज्ञाते अथवा बहि आत्म प्रेरणेन किम ज्ञाते भी किम अज्ञाते भी स्थित बहि स्थितेन भी किम यदि अज्ञाते मुत्रया हीति प्रेरते केन मानसं यदि अज्ञातं तर्हि ये श्रुति यदि उपनिषदानाम् अध्ययनं विना एवं कश्चित् मनसा एव परिकल्पयेत् तस्य बहु पदे पदे कृत्या केनोपनिषदमपि केनेषितं पतित प्रेषितं मनः केन प्राणः प्रथमः प्रैतियुक्तः केनेषितां वाचमिमां वदन्ति केनेषितं वाचमिमां वदन्ति केनेषितः वाचमिमां वदन्ति प्रेर्य प्रेरणकत्व प्रेर्य प्रेरणतत्कर्तृत्व द्वयैक्यात् उपपद्यते। अज्ञाते यदि न ज्ञातम् आत्म प्रेरणा
प्रेरणा यदि बहिर्वर्तते तर्हि अपि बाधा। तस्मात् ज्ञेयं समप्रैक्यवस्तु समग्र्यैक्यवस्तु शैवं व्यवस्थितं जी तथा स्मरण योगात् च स्मर्यते किं किं तथाविधम्। तथाविधम्। यदि च अज्ञातो विषयः तर्हि त्वम् अमुत्रयायी इति केन मनः प्रेरितो भविष्यति। केन मनः प्रेरितो भविष्यति। त्वम् अमुत्रयायी इति ज्ञानाय आत्मना आवश्यकत्वं भवति। अत्र तु विषयस्य स्वयं ज्ञानमयत्वाद् आत्मनो वैयर्थ्यम् आपतितम् इति प्रेरकस्यैव अभावः आसन्नः। तस्मात् प्रेर्यस्य प्रेरणां तत्कर्ता चेत्य अनयोर्द्वयोरैक्यस्य स्वीकरणात् एव सर्वं समञ्जसं स्यात्। त्वस्य प्रेर्य विभागे बह्व्यः विप्रतिपत्तयः समायान्ति। तासां समाधानार्थं ऐक्यम् आवश्यकम् इति एतावता साधितम्। तादृशं दृष्टता स्यात् अथवा ज्ञानमेव तत् दृष्टस्मरणयोरैक्ये स्थिते तदुपपद्यते। तादृशं दृष्टता स्यात् अथवा ज्ञानमेव तत् तस्मात् समस्तमपि एकतापन्नं पदार्थजातं शैवम्। शैव सिद्धांत स्वीकारे सत्येव व्यवस्थितत्वम् आपनोति नान्यथा। येषु एकदेशिनः साक्षात् शैवं न स्थापयन्ति। क्रमशः वेदात् शैवं शैवात् शैवं शैवात् वामं वामात् दक्षिणम् उत्तमम्। अच्छा दक्षिणात् भैरवे तंत्रे पुनः संस्कारम् एवं विधक्रमः वर्तते। इमे वैदिकं वेदे अंतःकरणादिभ्यः अतीतम् आत्मनः तत् अंतःकरण संसर्गोपाधिकेन चक्षुरादि द्वारा बहिर्निर्गम्य वृत्तिः घटादीन् व्याप्यान् कथं व्याप्नोति इति उपनिषदर्थं वर्तते। तत्र प्रेरकत्वं विस्पष्टतया उक्तम्। तो ये येषां बहु मीमांसया एवमेव ज्ञायते यत् वेद प्रमाणम् इमे न स्वीकुर्वन्ति। तो प्रेरितो मनः केन मनः प्रेरितो भविष्यति इति केनेषितं पतति प्रेषितं मनः। ये केन इति येन इति कैश्चित् केनेषितं पतति प्रेषितं मनः केन प्राणः केन अर्थ केन इत्यस्य वेदेषु येन इत्यपि अर्थः भवति। नैरुक्तिको अर्थः यथा भवति हिरण्यगर्भः संवर्धताग्रे भूतस्य जातः पतिरेतो आसीत् तदाधार पृथिवीं द्यामो देवां कस्मै देवाय हविषा विधेम। केचन कैश्चित् कस्मै देवाय इति अर्थे तस्मै देवाय हविषा विधेम इति अर्थः क्रियते। एवमेव केनेषितं पतितम् अतः येनेषितं पतितं प्रेषितं मनः येन प्राणः प्रथमं प्रैतियुक्तः एवमपि अस्य अर्थः सङ्गच्छति। तेषां मीमांसा केवल करटदन्ता मात्रम्। तथापि शैव सिद्धांत स्वीकारे सत्येव व्यवस्थितत्वम् आपनोति नान्यथा। यदि वैदिकानाम् अनन्तरं शैव सिद्धान्तः स्वीक्रियते तर्हि कापि बाधा नास्ति। यथावत् स्थितिः यथावत् भवति। अन्यत् च यदा मनसा स्मरणेन युगो भवति अर्थात् मनः कञ्चित् विषयं स्मरति तदातीते यादृग्दृष्टं तथाविधं तत्प्रकारकं किं कथं स्मर्यते ननु च यादृग्दृष्टं वस्तु तस्य स्मरणं दृष्टता वा भवेत् ज्ञानमेव वा एतद्व्यतिरिक्तं न कोऽपि तृतीयः पन्थः वर्तते। दृष्टस्मरणयोरैक्ये स्थिते तदुपपद्यते। तथा सा प्रत्यभिज्ञानात् य एवायं
इति स्थितिः युज्यते कथमत्रैव ज्ञानयोः कालभिन्नयोः द्वयोरैक्यम् अनैक्यं तदैक्यं भिन्नयोः कथम् अनैक्ये न स एवायम् इति स्यात् घटदण्डयोः। एतद्व्यतिरिक्तं न कोऽपि तृतीयः दृष्टता तु दृष्टपदार्थगतो धर्मः पदार्थान्तरवर्ती। दृष्टता वा दृश्यत्वं वा दृष्टता वा दृश्यत्वं वा कुत्र अस्ति इदं दृष्टता तु तस्मादैक्यम् इह स्पष्टं संसारे समवस्थितं एषैव वार्ता संयोगे वस्तुरूपतया स्थिते इति खलु। दृष्टस्मरणयोः ऐक्ये तदुपपद्यते। दृष्टता दृष्टत्वम् अत्र इदानीं कश्चित् अत्र प्रत्यवस्थितः ज्ञानं स्मरणं दृष्टस्मरणयोरैक्ये पूर्वकाले दृष्टस्य इदानीं स्मरणविषयीभूतस्य पदार्थस्य एकत्वे स्थिते सिद्धान्तरूपेण स्वीक्रियते सिद्धान्तरूपेण स्वीक्रियते उपपद्यते। तत्र दृष्टस्मरणयोरैक्ये स्थिते युज्यते कथम् अत्रैव ज्ञानयोः कालभिन्नयोः तथा सा प्रत्यभिज्ञानात् स एवायम् इति स्थितिः युज्यते कथमत्रैव ज्ञानयोः भिन्नकालयोः द्वयोरैक्यम् अनैक्यं वा द्वयोर्नाम दृष्टस्मरणयोः दृष्टस्मरणयोः ऐक्यम् अनैक्यं वा तदैक्यं भिन्नयोः कथम् अनैक्ये न स एवायम् इति स्यात् घटदण्डयोः। स एवायम् इति यदि च भवता नाङ्गीक्रियते ऐक्यं तर्हि अयं स एव इति वर्तमानकालविशिष्टस्य अयम् इति पदवाच्यस्य तथा अतीतकालविशिष्टस्य स इति पदवाच्यस्य पुरुषस्य सम्बन्धिनोः कालौ भिन्नौ ययौ तौ तयोः ज्ञानयोः अत्रैव अस्मिन्नेव प्रकरणे स्थितिसङ्गतिः कथमुच्यते न कथमपि संगतिः स्यात् एकतत्व अनङ्गीकारे इत्यर्थः। द्वयोरैक्यम् अनैक्यं वा तदैक्यं भिन्नयोः कथम् द्वयोः दृष्टस्मरणयोः यद्वा ज्ञानयोः भिन्नकालयोः ऐक्यपक्षे संगतिः न युज्यते अनैक्यपक्षे भी न युज्यते। न कथमपि संगतिः स्यात् एकतत्वानङ्गीकारे यदि एकतत्वम् अङ्गीक्रियते चित्वैक्ये सति एव सिद्ध्यति दृष्टस्मरणयोः भिन्नकालयोः ऐक्यं स्मर्यते स्मृत्यन्वया त्रिगुणवृत्ति दृगिन्द्रियेष योऽहं किं वर्तते श्रीमद्भागवते वर्तते 11वें स्कन्धे स्वप्ने सुषुप्त उपसंहरते स एकः स्वप्ने सुषुप्त उपसंहरते स एकः स्मृति अन्वयात् त्रिगुणवृत्ति दृगिन्द्रियेश इंद्रियेश भगवान परमात्मा स एव परमात्मा यः प्रसुप्तः येन यः स्वप्नं पश्यति यश्च जागृतावस्थायाः साक्षी स एक एव कथम् एक स्मृत्यन्वयात् नो चेत् भिन्नदेशे स्वप्नादौ भिन्नदेशे तत्र देशमपि भिन्नं भवति जागृतकालीनं देशः स्वप्नादौ न भवति वा सुषुप्तौ देशकालौ नैव अत्र च अन्तरेव तथा प्रतीतिः इत्युच्यते खलु वास्तविकदेशकालादिकं न भवति प्रातीतिकं भवेत्। उच्यतां भवतैव सह अयम् अनयोर्द्वयोर्मध्ये किम् ऐक्यमस्ति इमेपि अत्र पारङ्गताः सुष्ठुतया व्युत्पन्नाः सन्ति चतुर्वेदमहाभागाः। उच्यतां भवतैव सह अयं सोऽयम् अनयोर्द्वयोर्मध्ये किम् ऐक्यमस्ति अनैक्यम् ऐक्यमस्ति अनैक्यं वा यदि ऐक्यं मन्यते तदसङ्गतम् तद्देशकालाभ्याम् एतद्कालाभ्यां विशिष्टत्वात्
भिन्नयोर्द्वयोः पदार्थयोः ऐक्याभावात् सम्यक् सम्यक् किन्तु भवति ऐक्यं एवं न भवति। न भवति। अनैक्येजस्य कृते यथा परस्परं सर्वथा भिन्नयोः घटदण्डयोः न एकत्वं घटदण्डयोः तथा तदा प्रतिविज्ञातपदार्थयोः प्रतिविज्ञातपदार्थोऽपि पदार्थेपि तस्मात् ऐक्यं न भवति। सम्यक् अस्ति। इह पूर्वदृश्यमाने चराचरे चरात्मके संसारे ऐक्यम् एकतत्त्वस्य अनुस्यूतता असन्दिग्धं समवस्थितम् एषैव पुरोवर्णितैव वार्ता एकतत्त्वात्मता जगति धातुरूपतया नहीं जगत वस्तुरूपतया जगति वस्तुरूपतया वस्तुस्वरूपेण स्थिते वर्तमाने संयोगे विशेष संबंधे अपि अस्ति जी एकरूपता एकतत्त्वानुस्यूतता प्रत्येकम् अपि वस्तु केनापि अन्येन वस्तुना संयुक्तम् एव तिष्ठति संयुक्तम् एके तिष्ठति संयुक्तमेव तिष्ठति न कोऽपि पदार्थ एकाकी इति स च संयोगः सैव स्फुरणशीलः सत्ता अस्ति ते च संयोगवन्ता पदार्थाः परस्परं संयुक्ता दृश्यन्ताम् अन्यथा वा न वा दृश्यन्ताम् समस्तपदार्थानाम् एकत्वमताम् एव संगमः संगतिरस्ति अस्ति तस्य समाधानं कृतम् शिवकोद्वाहकानां च न्यायेषु अनुवर्ताम् शिवकोद्वाहकन्यायः भवति ये चतुः षट् जना शिविका ऊढारः यदि एकापि शिविका ऊढारः जवेन गच्छति इदानीं तेषां पदविन्यासः एकसदृशं भवति पदविन्यासः यदि मे एका भावना सर्वाः स्कन्धधाराः पृथक् सत्तावन्तु दृश्यन्ते किन्तु तेषां मनसि शिविकोद्वाहन विषयिणी एका भावना सर्वानपि तान् एकस्यामेव दिशायां प्रवाहयति तेषां एकः कश्चित् द्रौत्यम् इच्छति ते जनाः सर्वेपि शिविकावाहका झटिति झटिति चलन्ति शिथिलताम् इच्छन्ति तेषां गतिः मन्दा जायते तेषां क्वचित् यदि कश्चित् समूहे शिवकोद्वाहकानां समूहे वैषम्यं न भवति शिविकोद्वाहकानां च न्यायेषोऽनुवर्तताम् परचित्तपरिज्ञानात् तस्मात् ज्ञेयैक्यता ततः ज्ञेयैक्यतां परचित्तपरिज्ञानात् एवं अन्योन्यस्य चित्तेन चित्ज्ञानं भवति शिविकोद्वाहकानां नो चेत् कश्चित् जवेन गच्छति कश्चित् मन्दः गच्छति कश्चित् उत्पत्ति गच्छति तो जविकायां बहु आन्दोलनं भविष्यति शिविकायाम् उल्लोचे वा तो येषां गति परचित्तपरिज्ञानं भवति सर्वेषां सार्थसेना वनाद्यात्म सार्थसेना वनाद्यात्म जगत्यैक्यं स्फुटं स्थितम् सार्थ इदं जगत् सार्थवत् सार्थे सार्थवाः सेनावत् वनवत् वनवत् वा वरिवर्ति समवाय संबन्धः सेनावत् सार्थवत् सेनावत् वनवत् वा वरिवर्ति इदं जगत् तथा सार्थे यात्रिणाम् अस्तित्वं पृथक् भवति सार्थवत् नाम सार्थ अच्छा सार्थ येषां सार्थवाः इति सार्थवाः किं नाम येषां सार्थानां समूहः यात्रिणां समूहः एवं सार्थवत् यात्रिणाम् अस्तित्वं पृथक् भवति यथा वा सेनायां योद्धारः पृथक् भवन्ति तथा च वने वृक्षाणां सत्ता पृथक् परिरक्ष्यते किन्तु व्यवहारस्तु सार्ध सेना वनम् इति एकत्वेन भवति यतस्तत्र पार्थक्ये अपि ऐक्यम् अन्तर्हितं तथैव अत्र पुरोदृश्यमाने सर्वतो विलक्षणाकारे संसारेऽपि पृथक् पृथक् प्रतिभासमानेषु पदार्थेषु एका परमशिवात्मकता
राजमानः अस्ति इति नात्र सन्देहलेशावसरः। पुराप्यस्य विवेचनं जातम्। जी परमेश्वरस्य सामर्थ्येन एव अभेदे भेदं भेदे च अभेदं प्रतिभाति। तमेव अत्र पुनः विशदायते। फलचित्तपरिज्ञानात् तस्मात् ज्ञेये ऐक्यता ततः इति श्री शिवदृष्टौ अनुपत्तिचोदनालक्षणां चतुर्थं माहनिकं सम्पूर्णम्। तो संपूर्णे एकस्मिन् एव कस्मिंश्चित् पाण्डुलिप्याम् एकैकस्य आनिकस्य विधानं न लिखितम्। अनुपत्तिचोदनालक्षणं चतुर्थ। अनुपत्तिचोदना स्वयूथ्येषु जी तृतीये आसीत् स्व परपक्षतया वैयाकरणानां मतं निराकृतम्। निराकृतं नाम केवलं पश्यन्ति परिमितम् एव न भवति, पश्यन्ति जड़ा भवति। तथैव पश्यन्त्याः सूक्ष्मतरा एका वाक् भवति, परा वाक् सा च परमेश्वरा अविनाभावभूता। तया संवलितः परमेश्वरः सर्वात्मभावं प्राप्नोति। एक कस्मिंश्चित् उपनिषदे अपि वर्तते। पश्यन्ति जड़ा भवेत् इति कस्मिंश्चित् उपनिषदि वर्तते। योग कुंडलिनी उपनिषदे न जाने नादबिन्दु अथवा कस्मिंश्चित् उपनिषदे वर्तते, उपनिषदि वर्तते। अथ चेत् सर्वभावानाम् अचेत् जातं सम्पूर्णं जातं वा। इदानीं पञ्चमं स्वल्पम् अवशिष्टम्। तत्र प्रकाश्य प्रकाशकत्वं यत् परिधिः यः अस्माभिः विचारितं प्रकाशकत्वं परिधिः आसीत्। प्रकाशकत्वं नाम येषां मते सत्यत्वं स्वप्रकाशात्मकत्वं स्वप्रकाशत्वम् एव सत्यत्वं भवति। प्रकाशात्मकत्वं सत्वम् इति सत्यं भवति। सत्यत्वं भवति। तत् खण्डनखण्डखाद्यदृशा अत्र अन्यथानुपपत्तिः तु नामोल्लेखमात्रं वर्तते। उत्पल्लदेवाचार्यणस्य उपरि वृत्तिः किमपि न विशदीकृतं। तथापि ये खण्डनखण्डखाद्यरीत्या अस्य विचारः शक्यते। क्षुधक्षमः प्रसङ्गः, विचारक्षमः। जातम् अद्य कोऽपि नागतः, अन्यः कश्चित् आसीत् किम्? तत् प्रायः समस्या क्लेशः आसीत् मन्ये। तत्र टेक्निकल लॉगिन यापि वर्तते, यापि ये सर्वर् इत्यस्य मन्द्ये सति सम्यक् न प्रसरति। श्वः भविष्यति। अस्मिन् सम्पूर्णे पाठे इमे प्रबोध्यन्ते यदि कस्यचित् काचित् विप्रतिपत्तिः वा स्यात्, शङ्का वा स्यात्,